श्रीमते रामानुजाय नमः। जय श्रीमन्नारायण। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं प्रथमः स्कन्धः अथ पंचमोऽध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। सूत उवाच अथ तं सुखमासीन उपासीनं बृहत्स्रवाः देवर्षिः प्राह विप्रर्षिं वीणापाणिः स्वयन्निव। नारद उवाच पाराशर्या महाभागा भवतः कच्चिदात्मना परितुष्यति शारीर आत्मा मानस एव वा। जिज्ञासितं सुसम्पन्नमपि ते महदद्भुतं कृतवान् भारतं यस्त्वं सर्वार्था परिबृंहितं। जिज्ञासितमधीतं च यत्तद्ब्रह्म सनातनम् अथापि शोचस्यात्मानमकृतार्थ इव प्रभो। व्यास उवाच अस्त्येव मे सर्वमिदं त्वयोक्तं तथापि नात्मा परितुष्यते मे। तन्मूलमव्यक्तमगाधबोधं पृच्छामहे त्वात्मभवात्मभूतं। स वै भवान् वेद समस्तगुह्यमुपासितो यत्पुरुषः पुराणः। परावरेशो मनसैव विश्वं सृजत्यवत्यत्तिगुणैरसङ्गः। त्वं पर्यटन्नरकैव त्रिलोकीमन्तःसरो वायुरिवात्मसाक्षी। परावरे ब्रह्मणि धर्मतो व्रतैः स्नातस्य मे न्यूनमलं विचक्ष्व। श्रीनारद उवाच भवता नोदितप्रायं यशो भगवतो मलं। येनैवासौ न तुष्येत मन्ये तद्दर्शनमखिलं। यथा धर्मादयश्चार्था मुनिवर्यानुकीर्तिताः न तथा वासुदेवस्य महिमा ह्यनुवर्णितः। न यद्वचश्चित्रपदं हरेर्यशो जगत्पवित्रं प्रगृहीत कर्हिचित्। तद्वायसं तीर्थमुसन्ति मानसा न यत्र हंसा निगमन्ति शिक्षयाः। तद्वाग्विसर्गो जनताघविप्लवो यस्मिन् प्रतिश्लोकमबद्धवत्यपि। नामान्यनन्तस्य असोङ्कितानि यत् शृण्वन्ति गायन्ति गृणन्ति साधवः। नैष्कर्म्यमप्यच्युतभाववर्जितं न शोभते ज्ञानमलं निरञ्जनं। कुतः पुनः सस्वतभद्रमीश्वरेण चार्पितं कर्म यदप्यकारणम्। अथो महाभागभवानमोघदृक् शुचिस्रवाः सत्यरतो धृतव्रतः। उरुक्रमस्याखिलबन्धमुक्तये समाधिनानुस्वर तद्विचेष्टितं। ततोऽन्यथा किञ्चन यद्विवक्षतः पृथग्दृशस्तत्कृतरूपनामभिः। न कुत्रचित् क्वापि च दुःस्थितामतिर्लभेत वाताः तनौरिवास्पदं। जुगुप्सितं धर्मकृतेऽनुशासतः स्वभावरक्तः स महान् व्यतिक्रमः। यद्वाक्यतो धर्म इतीतरः स्थितो न मन्यते तस्य निवारणं जनः। विचक्षणो स्यार्हति वेदितुं विभोरनन्तपारस्य निवृत्तितः सुखं। प्रवर्तमानस्य गुणैरनात्मनस्ततो भवान् दर्शय चेष्टितं विभोः। त्यक्त्वा स्वधर्मं शरणाम्बुजं हरेर्भजन्म त्वत्पूर्वम्।